चण्डिकाकवचं श्रीगणेशाय नमः। अस्य श्रीचण्डिकाकवचस्य ब्रह्मा ऋषि अनुष्टुप्छन्दा चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्त्वतं श्रीजगदम्बा प्रीत्यर्थे जपे विनियोगा। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ यद्गुह्यं परं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहम्। ब्रह्मोवाच। अस्ति गुह्यतं विप्र सर्वभूतोपकारकं देव्यस्तु कवचं पुण्यं तसृष्णव महामुनि। प्रथमं शैलपुत्री, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं, पञ्चमं स्कन्दमातेति षष्ठकात्यायनीति च, सप्तमं कालरात्रिश्च महागौरीति चाष्टमं, नवं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तानेतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे, विषमे दुर्गे चैव भार्यतः शरणं गतः। न तेषां जायते किश्चित् शुभं रणसङ्कटे, नापदं तस्य पश्यामि शोकदुःखं भयं नहि। यस्तु भक्त्या स्मृतानुन् तेषा सिद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना, ऐन्द्री गजसमारूढा वैष्णवी गरुडासना, महेश्वरी वृषारूढा कौमारी शिखिवाहना, माहेश्वरी वृषारूढा कौमारी शिखिवाहना, लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया, श्वेतरूपधरा देवी ईश्वरी वृषवाहना, ब्राह्मी हंससमारूढा सर्वाभरणभूषिता, इत्यता मातरा सर्वा सर्वयोगसमन्विता, नानाभरणशोभाढ्या नानारत्नोपशोभिता, दृश्यन्ते रथमारूढा दिव्ये क्रोधसमाकुला, शङ्खचक्रगदाशक्तिहलं च मुशलायुधं, खेटकं तोमरं चैवं परशुपाशमिव च, कुन्तायुद्धं त्रिशूलं च शार्गमायुद्धमुत्तमं, दैत्यानां देहनाशाय भक्तनाम भयाय च, धारयन्तायुध्या नित्यं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमी, महाबले महोत्साहे महाभयविनाशिनि, त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि, प्राच्या रक्षतु मामेन्द्री अग्नेयामग्निदेवता। दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी, प्रत्यञ्चा वारुणी रक्षेद् वायव्या मृगवाहिनी, उन्दिचा रक्ष कौबेरी ईशान्या शूलधारिणी, ऊर्ध्वं ब्रह्माणि मे रक्षद् धस्ताद्वैष्णवी तथा। एवं दश दिशा रक्षे चामुण्डा शववाहना, जया मे अग्रता स्थातु विजया स्थातु पृष्ठता, अजिता वामपार्श्वे तु दक्षिणे च पराजिता, शिखा मे धृत्यनी रक्षे धूमामूर्ध्नि व्यवस्थिता, मालाधरी ललाटे च भ्रुवो रक्षद अश्विनी, त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके, शङ्खिनी चक्षुर्मध्ये श्रोत्रयो द्वारवासिनी, कपोलो कालिका रक्षेत् कर्णमूले तु शङ्करी, नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका, अधरे चामृतकला जिह्वया च सरस्वती, दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका, घण्टिका चित्रघण्टा च महामाया च तालुके, कामाक्षी चिम्बुकं रक्षे वाचमी सर्वमङ्गला, ग्रीवया भद्रकाली च पृष्ठवंशे धनुर्धरी, नीलग्रीवा बहिर्कण्ठे नलिकां नलकूबरी, स्कन्दयो खड्गिनी रक्षेत्। बाहू मे वज्रधारिणी। हस्तरयो दण्डिनी रक्षत अम्बिका चाङ्गुलिस्तथा नकाञ्चुलेश्वरी रक्षत कुक्षो रक्षन्नलेश्वरी। स्तनो रक्षन्महालक्ष्मीर्मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षत् गुह्यं गुह्येश्वरी तथा पूतना कामि कामेन्द्रं गुदे महिषवाहिनी। कट्यां भगवती रक्षेज्ज जानुनी विन्ध्यवासिनी जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी। गुल्फर्यो नारसिंही च पादौ चामिततेजसी पादाङ्गुलिः श्रीर्मे रक्षत् पादाधस्तलवासिनी। नखाद्रष्टकराली च केशां चैवोर्धकेशिनी। रोमकूपेषु कोबेरी त्वचं वागेश्वरी तथा रक्तमज्जावमाशान्यमस्ति मेदांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला अभेद्या सर्वसन्धिषु। शुक्रब्रह्माणि मे रक्षां छाया छत्रेश्वरी तथा अहंकार मनोबुद्धि रक्ष मे धर्मचारिणी। प्राणपानो तथा व्यान समानो दानमेव च वज्रहस्ता च मे रक्षे प्राणकल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्वं राजस्तमश्चैव रक्षन्नारायणी सदा। आयुरक्षतु वाराही धर्मरक्षतु वैष्णवी यशः कीर्ति च लक्ष्मी च धनं विद्यां च चक्रिणी। गोत्रमिन्द्राणि रक्षेत पशून्मे रक्ष चण्डिके। पुत्रान् रक्षे महालक्ष्मी भार्या रक्षतु भैरवी। पन्थान् सुपथा रक्षे सन्मार्गक्षेमकरी तथा। राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता। रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वरक्ष मे देवी जयन्ती पापनाशिनी। पद्मे न गच्छेतु यदि इच्छेतु शुभात्मना। कवचेनावृत्तो नित्यं यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजया सर्वकामिका। यं यं कामयते कामं तं तं प्राप्नोति निश्चितं। परमेश्वरं तुलं प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्य संग्रामेष्वपराजिता। त्रैलोक्यो तु भवेत्पूज्य कवचेनावृता पुमान्। इदं त्वा दिव्या कवचं देवनामपि दुर्लभं। यः पठेत् प्रयतो नित्यं त्रिसन्ध्या श्रद्धयान्वितः। दैवी कला भवेत्तस्य त्रैलोक्येष्वपराजितः। जीवेद्वर्षशतं साग्रमपमृत्युविवर्जिता। नश्यन्ति व्याधया सर्वे लूता विस्फोटकादया। स्थावरं जङ्गमं वापि कृत्रिमं चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचराखेश्वराश्चैव जलश्चावोपदेशिकः। सहजा कुजलामाला शाकिनी डाकिनी तथा। अन्तरिक्षिश्चरा घोरा डाकिन्यश्च महाबला। ग्रहभूतपिशाश्च यक्षगन्धर्वराक्षसा। ब्रह्मराक्षसवेताला कुष्माण्डा भैरवादया। नश्यन्ति दर्शनातस्य कवचैरुदि संस्थिते। मनोन्नतिर्भवेद्राज्ञस्तेजोवृद्धिकरं परम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशती चण्डी कृत्वा तु कवचं पुरा। यात् भूमण्डलं धत्ते सशैलवनकाननं। तव तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रकी। देहान्ते परमं स्थानं यत्सुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। लभते परमरूपं शिवेन सह मोदते। इति श्रीवाराहपुराणे हरिहरब्रह्म विरचितं देव्या कवच सम्पूर्णम्।